भव्यं ताम्रतत्त्वस्येशानः यदन्येनातिरोहति एतावानस्य महिमां तस्यायाञ्च गुस्सपुरुषः पाद अस्य सावकारितपादस्यामृतपादः पुरुषः पादोहस्य पुनः ततो विश्वं जक्रामतु सा सनानस्नेभिः तस्मात् विराजयायतां विराजोति पुरुषः सजातोस्य रचितवध्यात्मोऽपि ततःपुरः यत्पुरुषेण विषा देवा यज्ञमतन्वतां वसन्तस्याश्रिताख्यं विश्वविपस्सन्तविः सप्तास्य संपरिदः सप्तस्समिदः कृतां देवाय यज्ञन्नन्माना भद्रं पुरुषं वसं तं यज्ञं परीक्ष प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा इदन्तसाध्याश्रेत्से तस्मात् यज्ञा सर्वतः इतः सामान्ययज्ञिरे इतस्तस्मादजायत चन्द्रमा मनसो जातः चक्षो सूर्यो रजायत मुखादिन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं तेष्णौजौः समवर्तताम् तच्छाध्वमिति स स्तोत्रा तदा लोकागुम् अकल्पयन् यदा हवेतं पुरुषं महान्तम् आदिश्यवर्णेतमसः परस्तात् यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नागं महिमानं सचन्ते यत्र पूर्वे साध्यासन्ति देवाः अद्य सम्भूतपृथिवर्षाच्च विश्वकर्मणस्ताविशतद्रोपमेति इष्टं मनुष्याणाम् अमं मनुष्याणां सर्वं मनुष्याणां चक्षं योगावळीभे खादं यज्ञागातं यज्ञपति दैवी विश्वस्यरस्तनः स्वसर्वांशेभ्यः ऊर्ध्वञ्जिकादृश्यं तन्नो सत्यपदेशं चतुष्पदे ॐ शान्ति शान्ति शान्तिः अतो देवान्तरोदस्तर्विचक्रमे त्रेताथा निर्देवनं समोणमस्य वागुंसरे ॐ त्रिविराटक्रमेस्तद्गोपालाभ्यः ततो धर्माभिधारयन् यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्ति देवाः अक्षसम्भूतपृथिवर्षाच्च विश्वकर्मणस्तावितरद्रोपमेति इष्टं मनुष्याणाम् अमुं मनुष्याणां सर्वं मनुष्याणां तत्सं योरावणीहे खादं यज्ञागातं यज्ञोदये दैवी विश्वस्सरस्वरः स्वसर्वांशेभ्यः ऊर्ध्वञ्जिकादृश्यं तन्नो सत्यपदेशं चतुष्पदे ॐ शान्ति शान्ति शान्तिः